पुरासुरा वर्षशतं रणीषु निरन्तरेषु त्वदनुग्रहेण विजित्य दैत्यान् जननीमपि त्वां विस्मृत्य दृप्ता नितरां बभूवुः। मयैव दैत्या बलवत्तरेण हता न चान्यैरिति शक्रमुख्याः देवा अभूवन्नतिदर्पवन्तः त्वं देवी चान्तः कुरुषे स्म हासम्। तच्चित्तदर्पासुरनाशनाय तेजोमयं यक्षवपुर्दधाना त्वं नातिदूरे स्वयमाविरासीः त्वां वासवाद्या ददृशुः सुरौघाः। सद्यस्किलाशङ्क्यतैरिदं किं मायासुरीवेति ततो मघोना अग्निर्नियुक्तो भवतीमवाप्तः पृष्टस्त्वया कोऽसि कुतोऽसि चेति। स चाह सर्वैर्विदितोऽग्निरस्मि मय्येव तिष्ठत्यखिलं जगच्च शक्रोमि दग्धुं सकलं हविर्भुं मद्वीर्यतो दैत्यगणाजिताश्च। इतीरिता शुष्कतृणं त्वमेकं पुरो निधायाथ दहैतदाशु एवं ज्वलन्नग्निरिदं च दग्धुं कुर्वन् प्रयत्नं न शशाकमत्तः। स नष्टगर्भः सहसा निवृत्तः ततो नीलो वज्रभृता नियुक्तः त्वां प्राप्तवानग्निवदेव पृष्टो देवी स्वमाहात्म्यवचो बभाषे।